या मंगल कार्यों में कोई विघ्न आ रहे हों, पितृदोष हो, तो इस स्तुति को सुनकर पढ़कर आप अपने इस विघ्न को दूर कर सकते हैं। रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुद्धवपि नक्षत्राणां ग्रहाणां च वायवग्न्योर्नमस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलि प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलि नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तषु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधनांस्तथा अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहं ये तु तेजसी ये चैते सोमसूर्याग्निमूर्तयः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः सप्तव्याधा दशाणेषु मृगः कालञ्जरे गिरौ चक्रवाकाक्षरी द्वीपे हंसाः सरसी मानसे तेभिजाता कुरुक्षेत्रे ब्रह्मणः वेदपारगाः प्रतिष्ठा दीर्घमध्वान् यूयन् किमवसीदत इति पितरस्तुति।